હરિઓમ, જય શ્રી કૃષ્ણ. મારું નામ હૃદયા સંઘવી છે. આજે હું ગીતા જયંતીના નિમિત્તે 12મો અધ્યાય પઠન કરું છું. ઓમ શ્રી પરમાત્મને નમઃ. અથ દ્વાદશોऽધ્યાયઃ. અર્જુન ઉવાચ એવૌ સતતયુક્તાયે ભક્તાસ્ત્વાં પર્યુપાસતે યે ચાપ્યક્ષરમવ્યક્તં તેષાં કે યોગવિત્તમાઃ. શ્રી ભગવાનુવાચ મય્યા વેશ્યમનો યે માં નિત્યયુક્તા ઉપાસતે શ્રદ્ધયા પરયોપેતાઃ તે મે યુક્તતમા મતાઃ. યે ત્વક્ષરમનિર્દેશ્યમ અવ્યક્તં પર્યુપાસતે સર્વત્ર ગમચિંત્ય ચ કૂટસ્થમચલં ધ્રુવં સન્નિયમ્યેન્દ્રિયગ્રામં સર્વત્ર સમબુદ્ધયઃ તે પ્રાપ્નુવન્તિ મામેવ સર્વભૂતહિતે રતાઃ. ક્લેશોऽધિકતરસ્તેષાં અવ્યક્તાસક્તચેતસાम् અવ્યક્તા હિ ગતિર્દુઃખં દેહવદ્भिर्वाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव उत ऊर्ध्वान् संशयः अथ चित्तौ समाधातुं नाशक्नोषि मयि स्थिरम् अभ्यासयोगेन सततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोषि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासाच् ज्ञानात् ज्ञानो विशिष्यते ध्यानात् कर्म फलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःख सुखक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः सर्षामर्षद्वयोभेकैः मुक्तो यस्य च मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित्तः अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः. ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमाः भक्तास्तेति व मे प्रियाः. ओम तत्सद. इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम 12सोऽध्यायः. सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः. हरि ओम.